मुञ्जयमानसिकपूजास्तोत्रं का कैलासे कमनीयरत्नकथिते कल्पद्रुमूले स्थितं कर्पूरस्फटिकेन्दुसुन्दरतनुं कात्यायनी सेवितं गङ्गातुङ्गतरङ्गरञ्जितजटाभारं कृपासागरम् कण्टालं कृतशेषभूषणममुं मृत्युञ्जयं भावये आगत्य मृत्युञ्जयचन्द्रमौले व्याघ्राजिनालं कृतशूलपाने स्वभक्तसंरक्षणकामधेनो प्रसीद विश्वेश्वरपार्वती सा मरकतस्तम्भायुतालं कृते सौधे धूपसुवासिते मणिमये माणिक्यदीपांशिते ब्रह्मेन्द्रामरयोगिपुङ्गवघनैर्युक्ते च कल्पद्रुमैः श्रीमृत्युञ्जय सुस्थिरो भव विभौ माणिक्यसिंहासने मन्दारमल्लीकरवीरमाधवी पुन्नागनीलोत्पलचम्पकान्वितैः कर्पूरपाटीरसुवासितैर्जलैराधस्व सुगन्धपुष्प प्रकरैः सुवासितैर्वियन्नदीशीतलवारिभिः शुभैः त्रिलोकनाथार्तिहरार्ध्वमादराद्गृहान् मृत्युञ्जय सर्ववन्दिता हिमाम्बुवासितैस्तोयैः शीतलैरतिपावनैः मृत्युञ्जय महादेवा शुद्धा च मनमाचरा

सुकृतसमन्वितधेनुदुग्धयुक्तं शुभकरमधुपर्कमाहरत्वं त्रिनयन मृत्युहर त्रिलोकवं या पञ्चाश्रशान्तपञ्चास्या पञ्चपातकसंहरा पंचा पञ्चामृतस्नानमिदं कुरु मृत्युञ्जय प्रभो जगत्त्रयीख्यात समस्त समाहृतैः कल्मषहारिभिश्च स्नानं सुतोयैः समुदाचरत्वं मृत्युं जयानन्तगुणाभिरामानीतेनातिशुभ्रेणाकौशेयानामरद्रुमा मार्जयामि जटाभारं शिवमृत्युञ्जयप्रभो नानाहेमविचित्राणि क्षीरचीनाम्बराणि च विविधानि च दिव्यानि मृत्युञ्जयसुधारया विशुद्धमुक्ताफलजालरम्यं मनोहरं काञ्चन हेमसूत्रम् योपववीत परम भक्तिगम्या श्रीगंधम गणसार कुंकुमुत कस्तूरीका पूरी काले विरचितं मंदार संवासितं दिव्यं देवमनोहरं मणिमये पात्रे समारोपितं सर्वाङ्गेषु विलेपयामि सततं मृत्युञ्जय श्रीविभा अक्षतैर्धवलैर्दिव्यैः सम्यक् तिलसमन्वितैः मृत्युञ्जय महादेवां पूजयामि वृषध्वजा मल्लिका करवीरमल्लिकाकुसुमैः कर विस्तारय निजमकुटं मृत्युञ्जय पुण्डरीकनय नाप्ता माणिक्यपादुका द्वन्द्वे मौनिहृत्पद्ममन्दिरे पादौ सत्पद्मसदृशौ मृत्युञ्जय निवेशया माणिक्यकेयूरकिरीटहारैः काञ्चीमनिस्तापितकुण्डलैश्च मञ्जीरमुख्याभरणैर्मनोज्ञैरङ्गानि मृत्युञ्जय भूषयामि गजवदनस्कन्दध्रुते नातिस्वच्छेन चामरयुगेन मङ्गलदलकानपद्मां मृत्युञ्जय भावयामि हृत्पद्मे मुक्तातपत्रं शशिकोटिशुभ्रं शुभाप्रदं काञ्चनदण्डयुक्तम् माणिक्यसंस्थापित हेमकुम्भं मा सुरेशं मृत्युञ्जय मुकुरे निष्पटले त्रिगजद्गाढान्धकारे कन्दर्पकोटिशत्रुसे मृत्युञ्जय पश्य वदनामात्मीयं कर्पूरचूर्णं कपिलाज्यपूतं दास्यामि काले यसमन्वितैश्च समुद्भवं पावनगन्धधूपितं मृत्युञ्जयाङ्गं परिकल्पयामि वर्तित्रयोपितमखण्डदीप्तमोहरं बाह्यमधान्तरं च साज्यं समस्तामरवर्गहृत्यं सुरेशमृत्युञ्जयवं स राजन्नं मधुरान्वितं च मृदुलं माणिक्यपात्रे स्थितम् हिङ्गूजीरकसन्मरीचि मिलितैः सकैरणिकैशुफः साकं सहितं सद्यो घृतेनाप्लुतम् श्री मृत्युंजय पार्वती प्रिय विभोण भुज्यता कूष्मांडवा कपोटोलिका फलानि रम्या च कारवल्या सुपाकायुक्तानि सौरभा श्रीकंठ मृत्युंजय भक्ष शीतलं मधुरं स्वच्छं पावनं वासितं लघु मध्ये स्वीकुरु पानीयं शिवमृत्युञ्जयप्रभा शर्करा मिलितं स्निग्धं दुग्धान्नं गोग्रुतान्वितं कदलीफलसम्मिश्रं भुज्यता मृत्युसंहरा केवलमतिमाधुर्यं दुग्धैः स्निग्धैश्च शर्करा मिलितैः एलामरी च मिलितं मृत्युञ्जय देवं परमान्नं रम्भाचूतकपित्तकण्टकफलैर्द्राक्षारसस्पादुमर्कर्चूरैर्मधुरेक्षुकण्डशकलैः सन्नारिकेलाम्बुभिः कर्पूरेण सुवासितैर्युढ जलैर्माधुर्ययुक्तैर्विभो श्रीमृत्युञ्जयपूरय त्रिभुवननाधारं विशालोदरं मनोज्ञरं भावनखण्डखण्डितान् रुचिपदान् सर्षपजीरकांश्च ससौरपांसैन्धव सेवितां च गृहान् मृत्युञ्जय लोकवं या हिङ्गूजीरकसहितं विमलामलकं कपित्थमतिमधुरं विषकण्डाल्लवनयुतां मृत्युञ्जय तीर्पयामि जगदीशा सहितं दध्यन्नं चारु हेमपात्रस्तम् अमृतप्रतिनिधिमाट्यं मृत्युञ्जय भुज्यतां त्रिलोकेशा जम्बीरनीरां चितशृङ्गीरं मनोहरा मृदुपदं संसहसोपमुक्ष्वा मृत्युञ्जय श्रीकरुणा नागररामटयुक्तं सुललितं पतितं सहितं विबहरं मृत्युञ्जय क्रतुध्वंशीम् मन्दारहे माम्बुजगन्धयुक्तैर्मन्दाकिनी निर्मलपुण्यतायैः गृहाण मृत्युञ्जय पूर्णकामा श्रीमत्परा गगनधुनिर्विमलजलैर्मृत्युञ्जय पद्मरागपात्रगतैः मृगमदचन्दनपूर्णं प्रक्षालय चारुहस्तपदयुग्मम् पुम्नागमल्लिकाकुन्दवासितैर्जाह्नविजलैः मृत्युञ्जय महादेवा पुनराचमनं कुरु मौक्तिकचूर्णसमेतैर्मृगमदगनसारवासितैः पूगैः पर्णैः स्वर्णसमानैर्मृत्युञ्जयतेऽर्पयामि ताम्बूलं नीराजनं निर्मलदीप्तिमद्भिर्दीपाकुशैरुज्ज्वलमुच्छ्रितैश्च घण्टानिनादेन समर्पयामि मृत्युञ्जयाय त्रिपुरान्तकाय विरिञ्चि मुख्यामरबृन्दवन्दिते सरोजमत्साङ्कितचक्रचिह्निते ददामि मृत्युञ्जयपादपङ्कजे फनीन्द्रभूषे पुनरर्घ्यमीश्वर पुनाङ्गनीलोत्पलकुन्दजाजी मन्दारमल्लिकरवीरपङ्क जैः पुष्पाञ्जलिम् बिल्बदलैस्थूलस्यां मृत्युं जयाङ्ग्रं विनिवेशयामि पदे पदे सर्वतमो निकृन्तनं पदे पदे सर्वशुभप्रदायकम् प्रदक्षिणं भक्तियुतेन चेतसा करोमि मृत्युञ्जय रक्ष रक्ष मां नमो गौरीशाय स्फटिकधवलाङ्गाय च नमो नमो लोके सुत विबुधलोकाय च नमः नमः श्रीकण्ठाय क्षिपितपुरदैत्याय च नमो नमः फालाक्षाय स्मरमदविनाशाय च नमः संसारे परोगसहिते तापत्रयं क्रन्दिते नित्यं पुत्रकलत्रवित्तविलसत्पाशैर्निबद्धं दृढं गर्वान्धं बहुपापवर्गसहितं कारुण्यदृष्ट्या विभा श्रीमृत्युञ्जयपार्वतीप्रिय सदा मां पाहि सर्वेश्वरः सौधे रत्नमये नवोत्पलदलाकीर्णे च तल्पान्तरे कौसेयेन मनोहरेण धवलेनाच्छादिते सर्वसहा कर्पूरांशितमिलिते रम्योपधानत्वये पार्वत्या करपद्मलालितपदं जयं भावये चतुश्चत्वारिंशद्विलसतु चारेरमत मन पद भक्त बहिच पूजा शुभकी कौति प्रत्युषेसिदिवस मध्ये च पुमा प्रयाति श्री मृत्युंजय पदमिकाभुत पद प्रतर्लिंग मुतेर हंदर्शन सर मध्याह्ने हयमेततुल्यफलदं सायन्तने मोक्षदं भानोरस्तमये प्रदोषसमये पञ्चाक्षराराधनं तत्कालत्रयतुल्यमिष्टफलदं सद्यो नवद्यं दृढम् इति परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूजपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमृत्युञ्जयमानसिकपूजास्तोत्रं सम्पूर्णम्